अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। देशाय अस्ति अद्य शौर्यगाथा लेखनदिनं। 25तमे कारगिल विजय दिवसावसरे प्रधानमन्त्री नरेन्द्र मोदी कारगिल युद्ध स्मारकम् उपेत्य हुतिङ्गतेभ्यः वीरेभ्यः नमनं समर्पयिष्यति। कारगिल स्थले प्रधानमन्त्री नरेन्द्र मोदी शिङ्कुल्ला सुरंग इति परियोजनायाः कुर्यात् शिलान्यासं। रणनीतिकरूपेण महत्वपूर्णेन जगतः बृहत्तम परियोजना माध्यमेन लद्दाखस्य आर्थिक सामाजिक शक्तिः समेधिष्यते। बिहार राज्ये भाजपेति दलस्य नेतृत्वं कुर्यात् दिलीप जायसवालः। राजस्थाने मदन राठौड़ इत्येषः भविष्यति दलस्य अध्यक्षः। तावत् 6 राज्येषु प्रभारिणः अपि परिवर्तितं गताः। संसदः द्वयोः सदनयोः केन्द्रीय वित्त संकल्पपत्रे अद्यापि चर्चा अनुवर्तिष्यते। अर्थसंकल्पसत्रस्य अद्य अस्ति 5मं दिनं। सदनद्वयेऽपि उपस्थापयिष्यन्ते वैयक्तिकविधेयकानि अपि। कोंकण, गोवा, महाराष्ट्र, गुजरात राज्येषु प्रचंड वृष्टिपातः। अद्यापि महद्वृष्टेः संचेतना। पुणे नगरे समीपि विद्यालयाः पिनद्धाः। जनाः गृहे एव उपस्थातुं परामृष्टाः सन्ति। उत्तरप्रदेशे कावड़ यात्रा प्रवर्तमाना अस्ति। अद्य प्रभृति मुजफ्फरपुर, हापुड़, सहारनपुर जनपदानां समेपि विद्यालयाः, महाविद्यालयाः अगस्त मासस्य 2 दिनाङ्कं यावत् पिनद्धाः सन्ति। खेल वार्तासु ओलंपिक इति खेल महाकुम्भस्य अद्य प्रभृति पेरिस नगरे समारम्भः। 10,000 क्रीडकाः प्रतियोगितायां सम्मिलिताः भवेयुः। 17,000 भारतीय क्रीडकाः अपि 16 खेलेषु करिष्यन्ति प्रतिभागिताम्। अपि च महिलैष्या क्रिकेट चषक प्रतियोगितायाः उपान्त्यचक्रे अद्य भारतस्य साम्मुख्यं बांग्लादेशेन सह भविष्यति। उत्कृष्ट प्रदर्शनं विधाय भारतीयदलं समूहक्रमे सर्वाः स्पर्धाः सहजतया विजित्य उपान्त्यचक्रे प्रविष्टवत्। वार्ताः विस्तरेण। अद्य देशः 25तमं कारगिल विजय दिवसं परिपालयति। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी अद्य कारगिल युद्ध स्मारकम् उपेत्य देशाय सर्वोच्चं बलिदानं कृतवद्भ्यः वीरेभ्यः श्रद्धाञ्जलिं समर्पयिष्यति। अत्रान्तरे प्रधानमन्त्री रणनीतिकरूपेण महत्वपूर्णायाः शिङ्कुल्ला सुरंग इत्येतस्याः परियोजनायाः आन्तर्जालिकं प्रथमं विस्फोटमपि करिष्यति। ध्येयं यत् शिङ्कुल्ला सुरंग इत्येतस्याः परियोजनायाः निर्माणकार्यं लेहस्थलाय सर्वेषु अपि ऋतुषु सम्पर्कप्रदानम् उद्दिश्य विधास्यते। सुरङ्गस्य निर्माणानन्तरम् एषः जगतः सर्वाधिकः उत्तुङ्गसुरङ्गः भविष्यति, यद्धि लद्दाखस्थले आर्थिक-सामाजिक-विकासवर्धने साहाय्यं करिष्यति। संसदः सत्रस्य अद्य 5मः दिवसः अस्ति। अद्य द्वयोः सदनयोः केन्द्रीय अर्थसंकल्पना पत्रविषये अग्रे चर्चा अनुवर्तिष्यते। सहैव जम्मूकश्मीर संघ राज्यक्षेत्रस्य अर्थसंकल्पना पत्रविषये चर्चा उभयोः सदनयोः अग्रे वर्धिष्यते। लोकसभायाम् अद्य जम्मूकश्मीरस्य राज्यक्षेत्रस्य अनुदानयाचनासु चर्चा मतदानं च सूचीबद्धम् अस्ति। तत्रैव संसदः सत्रस्य चतुर्थे अर्थात् गतदिने लोकसभायाः कार्यारम्भे एव कोलाहलः दृष्टिङ्गतः। लोकसभाध्यक्षः ओम बिड़लाः विपक्षिदलानि सञ्चेतितवान् अथ उक्तवान् यत् आपत्तिजनकशब्दानां प्रयोगं नैव कुर्वन्तु इति। सममेव संसदीय कार्यमन्त्री किरेन रिजिजू इत्येषः कथितवान् यत् वित्तसंकल्पसत्रावधौ विपक्षिदलैः न तु राजनीतिविषये प्रत्युत वित्तसंकल्पपत्रविषये चर्चा कर्तव्या। इस सदन की बहुत मर्यादा है, उच्च परंपराएं रही है, परपाटी रही है। मेरा सभी लोगों से आग्रह है, चाहे सत्ता पक्ष हो, चाहे प्रतिपक्ष हो या बीच के सदस्य हो, सभी माननीय सदस्य
सदन के अंदर अपनी बात को कहें, चर्चा में भाग लें, मर्यादा रखें, कोई ऐसी टिप्पणी न करें जो सदन की मर्यादाओं के अनुकूल नहीं है और संसदीय परंपराओं के अनुकूल भी है। हम और कोशिश करें इस सदन में उच्च कोटि की परंपरा बने, प्रपाठ बने, लोग चर्चा करें कि 18वीं लोकसभा के अंदर चुनने वाले माननीय सदस्यों ने इस सदन की गरिमा को बढ़ाया, मर्यादा को बढ़ाया। रक्षामंत्री राजनाथ सिंहः लोकसभायां विपक्षेण आचरितस्य कोलाहलस्य विरोधं कृतवान्। अथ कोलाहलम् आचरितवतः विपक्षिसांसदान् निवेदितवान् यत् ते संसदः मर्यादाम् अनुपालयन्तु, एतदनुसारं शान्तिं च सन्धारयन्तु इति। संसदीयः कार्यमन्त्री किरेन रिजिजू इत्येषः विपक्षिदलैः कृतं कोलाहलम् आलोचितवान्। सः उक्तवान् यत् प्रथमे एव दिने अर्थसङ्कल्पपत्रम् अवलम्ब्य चर्चां नैव कृत्वा विपक्षिद्वारा केवलं राजनीतिकं वक्तव्यमेव प्रकाशितं गतम्। रिजिजू इत्येषः एतदपि उक्तवान् यत् विपक्षिदलानि केवलं प्रधानमन्त्रिणः निन्दां कुर्वन्ति यद्धि लोकतन्त्राय नैव उचितमिति। कल विपक्ष के लोग ने बजट के बारे में कुछ नहीं कहा, सिर्फ राजनीति की है। दो चीजें विपक्ष के लोगों ने किया है कल। पहला तो देश का जनादेश, जनता का जनादेश को अपमान किया है और प्रधानमंत्री जी को गाली देने का काम विपक्ष के लोगों ने किया है। ये लोकतंत्र के लिए ठीक नहीं है। राष्ट्रपति पदासीना द्रौपदी मुर्मू वर्या राष्ट्रपति भवन परिसरस्थिते केन्द्रीय विद्यालये छात्राणां कक्षां स्वीकृतवती। पर्यावरणविषये छात्रैः सह संवादं कुर्वन्ती राष्ट्रपतिवर्या पर्यावरणं संरक्षितुं छात्राणां विचारान् पृष्टवती। डॉक्टर राजेन्द्र प्रसाद केन्द्रीय विद्यालयस्य छात्राः अनेन संवादेन अतीव प्रसन्नाः आसन्। इंडस्ट्री होना चाहिए, लेकिन पोल्यूशन कैसे ज़्यादा कम से कम हो या ना हो, इसके लिए भी प्रावधान पहले करना चाहिए। और क्या करना चाहिए, घर पे हम एसी लगाते हैं, फिर रेफ्रिजरेटर हम यूज करते हैं, इससे भी ग्लोबल वार्मिंग बढ़ता है। इसलिए इसको कम करने के लिए हम लोगों को क्या करना चाहिए, ज़्यादा से ज़्यादा पेड़ लगाना चाहिए और हर चीज को कम से कम यूज करना चाहिए। उत्तर प्रदेशे कांवड़ यात्रा प्रवर्तमाना अस्ति। अद्य प्रभृति मुजफ्फरनगर, हापुड़, सहारनपुर जनपदानां समीपि विद्यालयाः, महाविद्यालयाः अगस्त मासस्य 2 दिनाङ्कं यावत् पिनद्धाः भविष्यन्ति। श्रावण मासे कांवड़ यात्रावधौ अति सम्मर्दकारणेन प्रशासनेन एषः विद्यालय पिधान निर्णयः स्वीकृतः अस्ति। कोंकण, गोवा, महाराष्ट्र, गुजरात राज्येषु प्रचंड वृष्टिपातः जायमानः अस्ति। अद्यापि तत्र तत्र महद्वृष्टेः सञ्चातना ऋतुविज्ञानविभागेन ख्यापिता अस्ति। पुणे नगरे समेऽपि विद्यालयाः पिनद्धाः सन्ति। तत्र जनाः गृहे एव उपस्थातुं परामृष्टाः सन्ति। जगतः बृहत्तमस्य ओलंपिक इति खेलमहाकुम्भस्य अद्य प्रभृति सोत्साहम् अथ उद्घाटनसमारोहेण समम् औपचारिकः समारम्भः भवति। प्रथमं तावत् एतेषां खेलानाम् इतिहासे उद्घाटनसमारोहस्य आयोजनं क्रीडाङ्गणे नैव अपितु सेन् नद्याः तटे विधीयते। ध्येयं यत् पेरिस् नगरम् ऐषमः तृतीयं वारम् एतेषां खेलानाम् आयोजनं करोति। अद्य अर्थात् जुलै मासस्य 26 दिनाङ्कतः ऑगस्ट मासस्य 11 दिनाङ्कं यावत् आयोजयिष्यमाणेषु एतेषु ओलंपिक खेलेषु प्रतिभागितां कर्तुं भारतेन 17,100 क्रीडकाः सम्प्रेषिताः सन्ति। 10,000 क्रीडकाः प्रतियोगितायां सम्मिलिताः भवेयुः। 17,100 भारतीय क्रीडकाः अपि 16 खेलेषु प्रतिभागितां तत्र करिष्यन्ति इति अवधेयम्। उद्घाटनसमारोहे भारतीय टेबल टेनिस् क्रीडायाः दिग्गज अचन्ता शरद कमलः अथ वारद्वयम् ओलंपिक पदकविजेत्री PV सिन्धुः भारतस्य ध्वजवाहकौ भविष्यतः।
महिलेशिया क्रिकेट चषक प्रतियोगितायाम् अद्य उपान्त्यचक्रे भारतीय महिला क्रिकेट दलस्य अद्य बांग्लादेश दलविरुद्धं साम्मुख्यं भवेत्। उत्कृष्ट प्रदर्शनं विधाय भारतीयं दलं समूहक्रमे सर्वाः स्पर्धाः सहजतया विजित्य उपान्त्यचक्रे प्रविष्टवत्। भारतीयं दलम् अस्यां स्पर्धायां प्रबल प्रतिस्पर्धिरूपेण क्रीडाङ्गणे अवतरिष्यति। भारतीयं दलं पाकिस्तान दलविरुद्धं 7 स्तोभैः, यूएई विरुद्धं 78 धावनाङ्कैः, नेपाल विरुद्धं च 82 धावनाङ्कैः विजयं प्राप्तवत् आसीत्। दर्शकानां दृष्टिः अधुना शेफाली वर्मायाः आक्रामक प्रदर्शने भविष्यति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।